श्री हरये नमः। त्वत्सेवोत्कर्षौघरिर्नाम पूर्वम् कालिन्ध्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले साक्ष्यं साक्षादैक्षताग्रे कदाचित् त्वद्वाहं तं सक्षुधं तृक्षसूनुं लीनं कञ्चिच्चक्षतं लक्षयन् सह तप्तश्चित्ते शब्दवान् अत्र चेत्त्वं जन्तुर्भोक्ता जीवितं चापि मोक्ता तस्मिन् काले काले अक्ष्वेल दर्पात् सर्पाराते कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षक्षिप्तस्तद्दुरापं प्रयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षा विक्षताः क्ष्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातम् काले तस्मिन्नेकदा शीरपाणिम् उक्त्वा याते यामुनं काननादं त्वय्युद्धा ग्रीष्म भीष्मोष्म तप्ता गो गोपाला व्यापिबन् क्ष्वेलतोयम् नश्यज्जीवान् विच्युतान् क्ष्मातलेतान् विश्वान् पश्यन्नच्युता त्वं दयात्रः प्राप्योपान्तं जीवयामासिथ द्राक् पीयूषाम्बो वर्षिभिः श्रीकटाक्षैः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः गावश्चैवं लब्धजीवा क्षणेन स्वीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागावपृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो न शरीरे भूयस्यन्तः काचिदानन्दमूर्च्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देत्युक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुक्तापाङ्गैरस्तरोगांस्तनोषि तादृग्भूतस्वेतकारुण्यभूमा रोगात् पाया वायुगेहाधिनाथा गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।